प्रिय मित्रों नमस्कार। ब्रह्म वैवर्त पुराण में हिमालय कृत भगवान शिव का यह स्तोत्र बहुत ही प्रभावशाली है। आइए पाठ शुरू करते हैं। श्री शिव स्तोत्रम। श्री गणेशाय नमः। हिमालय उवाच। त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः त्वं शिवः शिवदोऽनन्तः सर्वसंहारकारकः त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः प्रकृतिः प्रकृतिशश्च प्राकृतः प्रकृतेः परः नानारूपविधाता त्वं भक्तानां ध्यानहेतवे येषु रूपेषु यत्प्रीतिस्तत्तद्रूपं बिभर्षि च सूर्यस्त्वं सृष्टिजनक आधारः सर्वतेजसां सोमस्त्वं सस्यपाता च सततं शीतरश्मिना वायुस्त्वं वरुणस्त्वं च त्वमग्निः सर्वदाहकः इन्द्रस्त्वं देवराजश्च कालो मृत्युर्यमस्तथा मृत्युञ्जयो मृत्युर्मृत्युः कालकालो यमान्तकः वेदस्त्वं वेदकर्ता च वेदवेदाङ्गपारगः विदुषां जनकस्त्वं च विद्वांश्च विदुषां गुरुः मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं तत्फलप्रदः वाक्त्वं रागाधिदेवी त्वं तत्कर्ता तद्गुरुः स्वयं अहो सरस्वती बीजं कस्त्वां स्तोतुमिहेश्वरः इत्येवमुक्त्वा शैलेन्द्रस्तस्थौ धृत्वा पदाम्बुजं तत्रोवास तमाबोध्य चावरुह्य वृषाच्छिवः स्तोत्रमेतन्महापुण्यं त्रिसन्ध्यं यः पठेन्नरः मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे अपुत्रो लभते पुत्रं मासमेकं पठेद्यदि भार्याहीनो लभेद्भार्यां सुशीलां सुमनोहरां चिरकालगतं वस्तु लभते सहसा ध्रुवं राज्यभ्रष्टो लभेद्राज्यं शङ्करस्य प्रसादतः कारागारे श्मशाने च शत्रुग्रस्तेति सङ्कटे गभीरेति जलाकीर्णे भग्नपूतो विषादने रणमध्ये महाभीते हिंस्रजन्तुसमन्विते सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः। हिमालय उवाच। त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः त्वं शिवः शिवदोऽनन्तः सर्वसंहारकारकः त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः प्रकृतिः प्रकृतिशश्च प्राकृतः प्रकृतेः परः नानारूपविधाता त्वं भक्तानां ध्यानहेतवे येषु रूपेषु यत्प्रीतिस्तत्तद्रूपं बिभर्षि च सूर्यस्त्वं सृष्टिजनक आधारः सर्वतेजसां सोमस्त्वं सस्यपाता च सततं शीतरश्मिना वायुस्त्वं वरुणस्त्वं च त्वमग्निः सर्वदाहकः इन्द्रस्त्वं देवराजश्च कालो मृत्युर्यमस्तथा मृत्युञ्जयो मृत्युर्मृत्युः कालकालो यमान्तकः वेदस्त्वं वेदकर्ता च वेदवेदाङ्गपारगः विदुषां जनकस्त्वं च विद्वांश्च विदुषां गुरुः मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं तत्फलप्रदः वाक्त्वं रागाधिदेवी त्वं
तत्कर्ता तद्गुरुः स्वयम्। अहो सरस्वती बीजं कस्त्वां स्तोतुमिहेश्वरः। इत्येवमुक्त्वा शैलेन्द्रस्तस्थौ धृत्वा पदाम्बुजं तत्रोवास तमाबोध्य चावरुह्य वृषाच्छिवः। स्तोत्रमेतन्महापुण्यं त्रिसन्ध्यं यः पठेन्नरः मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे। अपुत्रो लभते पुत्रं मासमेकं पठेद्यदि भार्याहीनो लभेद्भार्यां सुशीलां सुमनोहरां। चिरकालगतं वस्तु लभते सहसा ध्रुवम्। राज्यभ्रष्टो लभेद्राज्यं शङ्करस्य प्रसादतः। कारागारे श्मशाने च शत्रुग्रस्तेति सङ्कटे गभीरेति जलाकीर्णे भग्नपोतो विषादने। रणमध्ये महाभीते हिंस्रजन्तुसमन्विते सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः। हिमालय उवाच त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः त्वं शिवः शिवदोऽनन्तः सर्वसंहारकारकः। त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः। प्रकृतिः प्रकृतिशश्च प्राकृतः प्रकृतेः परः। नानारूपविधाता त्वं भक्तानां ध्यानहेतवे। येषु रूपेषु यत्प्रीतिस्तत्तद्रूपं बिभर्षि च। सूर्यस्त्वं सृष्टिजनक आधारः सर्वतेजसां। सोमस्त्वं शस्यपाता च सततं शीतरश्मिना। वायुस्त्वं वरुणस्त्वं च त्वमग्निः सर्वदाहकः। इन्द्रस्त्वं देवराजश्च कालो मृत्युर्यमस्तथा। मृत्युञ्जयो मृत्युर्मृत्युः कालकालो यमान्तकः। वेदस्त्वं वेदकर्ता च वेदवेदाङ्गपारगः। विदुषां जनकस्त्वं च विद्वांश्च विदुषां गुरुः। मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं तत्फलप्रदः। वाक्त्वं रागाधिदेवी त्वं तत्कर्ता तद्गुरुः स्वयम्। अहो सरस्वती बीजं कस्त्वां स्तोतुमिहेश्वरः। इत्येवमुक्त्वा शैलेन्द्रस्तस्थौ धृत्वा पदाम्बुजं तत्रोवास तमाबोध्य चावरुह्य वृषाच्छिवः। स्तोत्रमेतन्महापुण्यं त्रिसन्ध्यं यः पठेन्नरः मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे। अपुत्रो लभते पुत्रं मासमेकं पठेद्यदि भार्याहीनो लभेद्भार्यां सुशीलां सुमनोहरां। चिरकालगतं वस्तु लभते सहसा ध्रुवम्। राज्यभ्रष्टो लभेद्राज्यं शङ्करस्य प्रसादतः। कारागारे श्मशाने च शत्रुग्रस्तेति सङ्कटे गभीरेति जलाकीर्णे भग्नपोतो विषादने। रणमध्ये महाभीते हिंस्रजन्तुसमन्विते सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः। हिमालय उवाच त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः त्वं शिवः शिवदोऽनन्तः सर्वसंहारकारकः। त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः। प्रकृतिः प्रकृतिशश्च प्राकृतः प्रकृतेः परः।
नानारूपविधाता त्वं भक्तानां ध्यानहेतवे येषु रूपेषु यत्प्रीतिस्तत्तद्रूपं बिभर्षि च सूर्यस्त्वं सृष्टिजनक आधारः सर्वतेजसां सोमस्त्वं सस्यपाता च सततं शीतरश्मिना वायुस्त्वं वरुणस्त्वं च त्वमग्निः सर्वदाहकः इन्द्रस्त्वं देवराजश्च कालो मृत्युर्यमस्तथा मृत्युञ्जयो मृत्युर्मृत्युः कालकालो यमान्तकः वेदस्त्वं वेदकर्ता च वेदवेदाङ्गपारगः विदुषां जनकस्त्वं च विद्वांश्च विदुषां गुरुः मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं तत्फलप्रदः वाक्त्वं रागाधिदेवी त्वं तत्कर्ता तद्गुरुः स्वयम् अहो सरस्वती बीजं कस्त्वां स्तोतुमिहेश्वरः इत्येवमुक्त्वा शैलेन्द्रस्तस्थौ धृत्वा पदाम्बुजं तत्रोवास तमाबोध्य चावरुह्य वृषाच्छिवः स्तोत्रमेतन्महापुण्यं त्रिसन्ध्यं यः पठेन्नरः मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे अपुत्रो लभते पुत्रं मासमेकं पठेद्यदि भार्याहीनो लभेद्भार्यां सुशीलां सुमनोहरां चिरकालगतं वस्तु लभते सहसा ध्रुवम् राज्यभ्रष्टो लभेद्राज्यं शङ्करस्य प्रसादतः कारागारे श्मशाने च शत्रुग्रस्तेति सङ्कटे गभीरेति जलाकीर्णे भग्नपूतो विषादने रणमध्ये महाभीते हिंस्रजन्तुसमन्विते सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः। हिमालय उवाच त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः त्वं शिवः शिवदोऽनन्तः सर्वसंहारकारकः त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः प्रकृतिः प्रकृतिशश्च प्राकृतः प्रकृतेः परः नानारूपविधाता त्वं भक्तानां ध्यानहेतवे येषु रूपेषु यत्प्रीतिस्तत्तद्रूपं बिभर्षि च सूर्यस्त्वं सृष्टिजनक आधारः सर्वतेजसां सोमस्त्वं सस्यपाता च सततं शीतरश्मिना वायुस्त्वं वरुणस्त्वं च त्वमग्निः सर्वदाहकः इन्द्रस्त्वं देवराजश्च कालो मृत्युर्यमस्तथा मृत्युञ्जयो मृत्युर्मृत्युः कालकालो यमान्तकः वेदस्त्वं वेदकर्ता च वेदवेदाङ्गपारगः विदुषां जनकस्त्वं च विद्वांश्च विदुषां गुरुः मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं तत्फलप्रदः वाक्त्वं रागाधिदेवी त्वं तत्कर्ता तद्गुरुः स्वयम् अहो सरस्वती बीजं कस्त्वां स्तोतुमिहेश्वरः इत्येवमुक्त्वा शैलेन्द्रस्तस्थौ धृत्वा पदाम्बुजं तत्रोवास तमाबोध्य चावरुह्य वृषाच्छिवः स्तोत्रमेतन्महापुण्यं त्रिसन्ध्यं यः पठेन्नरः मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे अपुत्रो लभते पुत्रं मासमेकं पठेद्यदि भार्याहीनो लभेद्भार्यां सुशीलां सुमनोहरां
चिरकालगतं वस्तु लभते सहसा ध्रुवम्। राज्यभ्रष्टो लभेद्राज्यं शङ्करस्य प्रसादतः। कारागारे श्मशाने च शत्रुग्रस्तेति सङ्कटे। गभीरेति जलाकीर्णे भग्नपूतो विषादने। रणमध्ये महाभीते हिंस्रजन्तुसमन्विते। सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः। हिमालय उवाच त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः। त्वं शिवः शिवदोऽनन्तः सर्वसंहारकारकः। त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः। प्रकृतिः प्रकृतिशश्च प्राकृतः प्रकृतेः परः। नानारूपविधाता त्वं भक्तानां ध्यानहेतवे। येषु रूपेषु यत्प्रीतिस्तत्तद्रूपं बिभर्षि च। सूर्यस्त्वं सृष्टिजनक आधारः सर्वतेजसां। सोमस्त्वं शस्यपाता च सततं शीतरश्मिना। वायुस्त्वं वरुणस्त्वं च त्वमग्निः सर्वदाहकः। इन्द्रस्त्वं देवराजश्च कालो मृत्युर्यमस्तथा। मृत्युञ्जयो मृत्युर्मृत्युः कालकालो यमान्तकः। वेदस्त्वं वेदकर्ता च वेदवेदाङ्गपारगः। विदुषां जनकस्त्वं च विद्वांश्च विदुषां गुरुः। मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं तत्फलप्रदः। वाक्त्वं रागाधिदेवी त्वं तत्कर्ता तद्गुरुः स्वयम्। अहो सरस्वती बीजं कस्त्वां स्तोतुमिहेश्वरः। इत्येवमुक्त्वा शैलेन्द्रस्तस्थौ धृत्वा पदाम्बुजम्। तत्रोवास तमाबोध्य चावरुह्य वृषाच्छिवः। स्तोत्रमेतन्महापुण्यं त्रिसन्ध्यं यः पठेन्नरः। मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे। अपुत्रो लभते पुत्रं मासमेकं पठेद्यदि। भार्याहीनो लभेद्भार्यां सुशीलां सुमनोहरां। चिरकालगतं वस्तु लभते सहसा ध्रुवम्। राज्यभ्रष्टो लभेद्राज्यं शङ्करस्य प्रसादतः। कारागारे श्मशाने च शत्रुग्रस्तेति सङ्कटे। गभीरेति जलाकीर्णे भग्नपूतो विषादने। रणमध्ये महाभीते हिंस्रजन्तुसमन्विते। सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः। हिमालय उवाच त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः। त्वं शिवः शिवदोऽनन्तः सर्वसंहारकारकः। त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः। प्रकृतिः प्रकृतिशश्च प्राकृतः प्रकृतेः परः। नानारूपविधाता त्वं भक्तानां ध्यानहेतवे। येषु रूपेषु यत्प्रीतिस्तत्तद्रूपं बिभर्षि च। सूर्यस्त्वं सृष्टिजनक आधारः सर्वतेजसां। सोमस्त्वं शस्यपाता च सततं शीतरश्मिना। वायुस्त्वं वरुणस्त्वं च त्वमग्निः सर्वदाहकः। इन्द्रस्त्वं देवराजश्च कालो मृत्युर्यमस्तथा। मृत्युञ्जयो मृत्युर्मृत्युः कालकालो यमान्तकः। वेदस्त्वं वेदकर्ता च
वेदवेदाङ्गपारगः विदुषां जनकस्त्वञ्च विद्वांश्च विदुषां गुरुः मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं तत्फलप्रदः वाक्त्वं रागाधिदेवी त्वं तत्कर्ता तद्गुरुः स्वयम् अहो सरस्वती बीजं कस्त्वां स्तोतुमिहेश्वरः इत्येवमुक्त्वा शैलेन्द्रस्तस्थौ धृत्वा पदाम्बुजं तत्रोवास तमाबोध्य चावरुह्य वृषाच्छिवः स्तोत्रमेतन्महापुण्यं त्रिसन्ध्यं यः पठेन्नरः मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे अपुत्रो लभते पुत्रं मासमेकं पठेद्यदि भार्याहीनो लभेद्भार्यां सुशीलां सुमनोहरां चिरकालगतं वस्तु लभते सहसा ध्रुवं राज्यभ्रष्टो लभेद्राज्यं शङ्करस्य प्रसादतः कारागारे श्मशाने च शत्रुग्रस्तेति सङ्कटे गभीरेति जलाकीर्णे भग्नपोतो विषादने रणमध्ये महाभीते हिंस्रजन्तुसमन्विते सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः हिमालय उवाच त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः त्वं शिवः शिवदोऽनन्तः सर्वसंहारकारकः त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः प्रकृतिः प्रकृतिशश्च प्राकृतः प्रकृतेः परः नानारूपविधाता त्वं भक्तानां ध्यानहेतवे येषु रूपेषु यत्प्रीतिस्तत्तद्रूपं बिभर्षि च सूर्यस्त्वं सृष्टिजनक आधारः सर्वतेजसां सोमस्त्वं सस्यपाता च सततं शीतरश्मिना वायुस्त्वं वरुणस्त्वं च त्वमग्निः सर्वदाहकः इन्द्रस्त्वं देवराजश्च कालो मृत्युर्यमस्तथा मृत्युञ्जयो मृत्युमिरत्युः कालकालो यमान्तकः वेदस्त्वं वेदकर्ता च वेदवेदाङ्गपारगः विदुषां जनकस्त्वं च विद्वांश्च विदुषां गुरुः मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं तत्फलप्रदः वाक्त्वं रागाधिदेवी त्वं तत्कर्ता तद्गुरुः स्वयम् अहो सरस्वती बीजं कस्त्वां स्तोतुमिहेश्वरः इत्येवमुक्त्वा शैलेन्द्रस्तस्थौ धृत्वा पदाम्बुजं तत्रोवास तमाबोध्य चावरुह्य वृषाच्छिवः स्तोत्रमेतन्महापुण्यं त्रिसन्ध्यं यः पठेन्नरः मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे अपुत्रो लभते पुत्रं मासमेकं पठेद्यदि भार्याहीनो लभेद्भार्यां सुशीलां सुमनोहरां चिरकालगतं वस्तु लभते सहसा ध्रुवं राज्यभ्रष्टो लभेद्राज्यं शङ्करस्य प्रसादतः कारागारे श्मशाने च शत्रुग्रस्तेति सङ्कटे गभीरेति जलाकीर्णे भग्नपोतो विषादने रणमध्ये महाभीते हिंस्रजन्तुसमन्विते सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः हिमालय उवाच त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः
त्वं शिवः शिवदोऽनन्तः सर्वसंहारकारकः त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः प्रकृतिः प्रकृतिशश्च प्राकृतः प्रकृतेः परः नानारूपविधाता त्वं भक्तानां ध्यानहेतवे येषु रूपेषु यत्प्रीतिस्तत्तद्रूपं बिभर्षि च सूर्यस्त्वं सृष्टिजनक आधारः सर्वतेजसां सोमस्त्वं सस्यपाता च सततं शीतरश्मिना वायुस्त्वं वरुणस्त्वं च त्वमग्निः सर्वदाहकः इन्द्रस्त्वं देवराजश्च कालो मृत्युर्यमस्तथा मृत्युञ्जयो मृत्युर्मृत्युः कालकालो यमान्तकः वेदस्त्वं वेदकर्ता च वेदवेदाङ्गपारगः विदुषां जनकस्त्वं च विद्वांश्च विदुषां गुरुः मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं तत्फलप्रदः वाक्त्वं रागाधिदेवी त्वं तत्कर्ता तद्गुरुः स्वयम् अहो सरस्वती बीजं कस्त्वां स्तोतुमिहेश्वरः इत्येवमुक्त्वा शैलेन्द्रस्तस्थौ धृत्वा पदाम्बुजं तत्रोवास तमाबोध्य चावरुह्य वृषाच्छिवः स्तोत्रमेतन्महापुण्यं त्रिसन्ध्यं यः पठेन्नरः मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे अपुत्रो लभते पुत्रं मासमेकं पठेद्यदि भार्याहीनो लभेद्भार्यां सुशीलां सुमनोहरां चिरकालगतं वस्तु लभते सहसा ध्रुवम् राज्यभ्रष्टो लभेद्राज्यं शङ्करस्य प्रसादतः कारागारे श्मशाने च शत्रुग्रस्तेति सङ्कटे गभीरेति जलाकीर्णे भग्नपोतो विषादने रणमध्ये महाभीते हिंस्रजन्तुसमन्विते सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः। हिमालय उवाच त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः त्वं शिवः शिवदोऽनन्तः सर्वसंहारकारकः त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः प्रकृतिः प्रकृतिशश्च प्राकृतः प्रकृतेः परः नानारूपविधाता त्वं भक्तानां ध्यानहेतवे येषु रूपेषु यत्प्रीतिस्तत्तद्रूपं बिभर्षि च सूर्यस्त्वं सृष्टिजनक आधारः सर्वतेजसां सोमस्त्वं सस्यपाता च सततं शीतरश्मिना वायुस्त्वं वरुणस्त्वं च त्वमग्निः सर्वदाहकः इन्द्रस्त्वं देवराजश्च कालो मृत्युर्यमस्तथा मृत्युञ्जयो मृत्युर्मृत्युः कालकालो यमान्तकः वेदस्त्वं वेदकर्ता च वेदवेदाङ्गपारगः विदुषां जनकस्त्वं च विद्वांश्च विदुषां गुरुः मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं तत्फलप्रदः वाक्त्वं रागाधिदेवी त्वं तत्कर्ता तद्गुरुः स्वयम् अहो सरस्वती बीजं कस्त्वां स्तोतुमिहेश्वरः इत्येवमुक्त्वा शैलेन्द्रस्तस्थौ धृत्वा पदाम्बुजं तत्रोवास तमाबोध्य चावरुह्य वृषाच्छिवः स्तोत्रमेतन्महापुण्यं
त्रिसन्ध्यं यः पठेन्नरः मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे। अपुत्रो लभते पुत्रं मासमेकं पठेद्यदि भार्याहीनो लभेद्भार्यां सुशीलां सुमनोहरां। चिरकालगतं वस्तु लभते सहसा ध्रुवम्। राज्यभ्रष्टो लभेद्राज्यं शङ्करस्य प्रसादतः। कारागारे श्मशाने च शत्रुग्रस्तेति सङ्कटे। गभीरेति जलाकीर्णे भग्नपोतो विषादने। रणमध्ये महाभीते हिंस्रजन्तुसमन्विते। सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः। हिमालय उवाच त्वं ब्रह्मा सृष्टिकर्ता च त्वं विष्णुः परिपालकः। त्वं शिवः शिवदोऽनन्तः सर्वसंहारकारकः। त्वमीश्वरो गुणातीतो ज्योतिरूपः सनातनः। प्रकृतिः प्रकृतिशश्च प्राकृतः प्रकृतेः परः। नानारूपविधाता त्वं भक्तानां ध्यानहेतवे। येषु रूपेषु यत्प्रीतिस्तत्तद्रूपं बिभर्षि च। सूर्यस्त्वं सृष्टिजनक आधारः सर्वतेजसां। सोमस्त्वं सस्यपाता च सततं शीतरश्मिना। वायुस्त्वं वरुणस्त्वं च त्वमग्निः सर्वदाहकः। इन्द्रस्त्वं देवराजश्च कालो मृत्युर्यमस्तथा। मृत्युञ्जयो मृत्युः कालकालो यमान्तकः। वेदस्त्वं वेदकर्ता च वेदवेदाङ्गपारगः। विदुषां जनकस्त्वं च विद्वांश्च विदुषां गुरुः। मन्त्रस्त्वं हि जपस्त्वं हि तपस्त्वं तत्फलप्रदः। वाक्त्वं रागाधिदेवी त्वं तत्कर्ता तद्गुरुः स्वयम्। अहो सरस्वती बीजं कस्त्वां स्तोतुमिहेश्वरः। इत्येवमुक्त्वा शैलेन्द्रस्तस्थौ धृत्वा पदाम्बुजम्। तत्रोवास तमाबोध्य चावरुह्य वृषाच्छिवः। स्तोत्रमेतन्महापुण्यं त्रिसन्ध्यं यः पठेन्नरः मुच्यते सर्वपापेभ्यो भयेभ्यश्च भवार्णवे। अपुत्रो लभते पुत्रं मासमेकं पठेद्यदि भार्याहीनो लभेद्भार्यां सुशीलां सुमनोहरां। चिरकालगतं वस्तु लभते सहसा ध्रुवम्। राज्यभ्रष्टो लभेद्राज्यं शङ्करस्य प्रसादतः। कारागारे श्मशाने च शत्रुग्रस्तेति सङ्कटे। गभीरेति जलाकीर्णे भग्नपोतो विषादने। रणमध्ये महाभीते हिंस्रजन्तुसमन्विते। सर्वतो मुच्यते स्तुत्वा शङ्करस्य प्रसादतः। श्रीब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे हिमालयकृतं शिवस्तोत्रम्। जय जय श्री शिवार्पणमस्तु। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को ज़्यादा से ज़्यादा सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव।